श्रीहनुमति स्तोत्रम्। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य। वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्ता वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य। वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। श्री हनुमतिस्तोत्रं सम्पूर्णम्।